महिषासुरः इति नाम असुरः जन्म प्राप्तवान्। महिषासुरः वर्धमानः जातः। इदानीं सः सर्वान् जनान् मुनीन् देवान् पीडयन् अस्ति। अग्रे किं वर्तते इति पश्यामः। ॐ इन्द्राय स्वाहा, इन्द्राय इदन्न मम, वायवे स्वाहा, वायवे इदन्न मम, अग्नये स्वाहा, अग्नये इदन्न मम। भवान् कः? किमर्थम् अस्मान् पीडयन् अस्ति? वयं लोककल्याणार्थं यागं कुर्वन्तः स्मः, हानिं न करोतु। एतत् अकार्यम्, इदानीमेव स्थगयतु। अहं महिषासुरः, अहमेव लोकानाम् अधिपतिः, मम एव उपदेशं करोति वा भवन्तां प्राणहरणं करोमि। तिष्ठन्तु तिष्ठन्तु, कः विषयः? अभयं ददामि, वदतु। महिषासुरनाम राक्षसः लोकान् पीडयन् अस्ति, राक्षसेभ्यः अस्मान् रक्षतु। अस्तु, वयं देवताः आगत्य राक्षसैः सह युद्धं कृत्वा तान् मारयामः। वरुण, अग्ने, वायो, गन्धर्वाः सर्वे सिद्धाः भवन्तु। अस्तु। युद्धं वर्तते। इदानीम् अहमेव इन्द्रः। विजयतां विजयतां, महिषासुरः विजयतां, स्वर्गलोकानाम् अधिपतिः विजयतां। अस्मान् रक्ष रक्ष, विष्णो शङ्कर पाहि पाहि, अस्मान् पाहि। अहो, को विशेषः? सर्वे देवाः सम्मिल्य भीत्या धावित्वा आगतवन्तः खलु? किमपि अकार्यं जातं वा? भवद्भ्याम् अज्ञातः विषयः कः अस्ति? राक्षसानां पीडनं सोढुं न शक्नुमः। हो, पुनः राक्षसाः देवलोकं प्रति आक्रमणं कृतवन्तः वा? सत्यं प्रभो, इदानीं महिषासुरः अस्मान् जित्वा इन्द्रपदवीम् अपहृतवान् अस्ति। सत्यम्, अस्माकं पदवीम् अपि अपहृतवान्। हरिहरयोः क्रोधात् दुर्गा उत्पन्ना। Ha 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 ha
ಸಮೇದಿನಿ ವಿಶ್ವವಿನೋದಿನಿ ನಂದನುತೆ ಗಿರಿವರವಿಂದೆ ಶಿರೋದಿನಿ ವಾಸಿನಿ ವಿಷ್ಣು ವಿಲಾಸಿನಿ ಜಿಷ್ಣುನುತೆ ಐಗಿರಿ ನಂದಿನಿ ನಂದಿತ ಮೇದಿನಿ ವಿಶ್ವ ವಿನೋದಿನಿ ನಂದನುತೆ ಗಿರಿವರವಿಂಧ್ಯ ಶಿರೋಧಿನಿ ವಾಸಿನಿ ವಿಷ್ಣು ವಿಲಾಸಿನಿ ಜಿಷ್ಣುನುತೆ ಭಗವತಿ ಹೇ ಸಿದ್ಧಿ ಕಂಠ ಕುಟುಂಬಿನಿ ಭೂರಿ ಕುಟುಂಬಿನಿ ಭೂರಿ ಕೃತೆ ಜಯ ಜಯ ಹೇ ಮಹಿಷಾಸುರ ಮರ್ದಿನಿ ರಮ್ಯ ಕಪರ್ಧಿ